प्रिय भक्तों नमस्कार। नवरात्रि के पाँचवें दिन देवी स्कंदमाता की पूजा की जाती है। आज के इस वीडियो में माँ स्कंदमाता के मंत्र, ध्यान, स्तोत्र, कवच का पाठ करेंगे। ओम देवी स्कंदमातायै नमः। सिंहासनगता नित्यं पद्माञ्चितकरद्वया शुभदास्तु सदा देवी स्कंदमाता यशस्विनी। या देवी सर्वभूतेषु मां स्कंदमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कंदमाता यशस्विनीं। धवलवर्णा विशुद्धचक्रस्थितां पञ्चमदुर्गा त्रिनेत्राम् अभयपद्मयुग्मकरां दक्षिण ऊरुपुत्रधरां भजें। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणिरत्नकुण्डलधारिणीं प्रफुल्लवन्दनापल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलीनितम्बनीं। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छसागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकौपकारिणी सुरेन्द्रवैरघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमञ्जुलां प्रजायनीं प्रजावती नमामि मातरं सतीं। स्वकर्मकारगे गतिं हरिप्रयाच्च पार्वतीम् अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिभुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ऐं बीजान्लिका देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता। श्रीं ह्रीं हुं ऐं देवी परवस्या पातु सर्वदा। सर्वाङ्गं मे सदा पातु स्कन्दमाता पुत्रप्रदा। वाणवाणामृते हुं फड्बीजसमन्विता उत्तरस्या तथाग्ने च वारुणे नैरृतेऽवतु। इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। ॐ देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। देवी स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु। माँ स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्वनीं धवलवर्णा विशुद्धचक्रस्थितां पञ्चमदुर्गा त्रिनेत्राम् अभयपद्मयुग्मकरां दक्षिण ऊरुपुत्रधरां भजें पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणिरत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलीनितम्बनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छसागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकौपकारिणी सुरेन्द्रवैरघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमञ्जुलां प्रजायनीं प्रजावती नमामि मातरं सतीं स्वकर्मकारगे गतिं हरिप्रयाच्च पार्वतीम् अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिभुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ऐं बीजान्लिका देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता। श्रीं ह्रीं हुं ऐं देवी परवस्या पातु सर्वदा सर्वाङ्गं मे सदा पातु स्कन्दमाता पुत्रप्रदा। वाणवाणामृते हुं फड्बीजसमन्विता उत्तरस्या तथाग्ने च वारुणे नैरृतेऽवतु। इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। ॐ देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। देवी स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मां स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्वनीं धवलवर्णा विशुद्धचक्रस्थितां पञ्चमदुर्गा त्रिनेत्राम् अभयपद्मयुग्मकरां। दक्षिण ऊरु पुत्रधरां भजेम। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणिरत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलीनितम्बनीं। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छसागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकौपकारिणी सुरेन्द्रवैरघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमञ्जुलां प्रजायनीं प्रजावती नमामि मातरं सतीं। स्वकर्मकारगे गतिं हरिप्रयाच्च पार्वतीम् अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिभुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ऐं बीजान्लिका देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता। श्रीं ह्रीं हुं ऐं देवी परवस्या पातु सर्वदा सर्वाङ्गं मे सदा पातु स्कन्दमाता पुत्रप्रदा। वाणवाणामृते हुं फड्बीजसमन्विता उत्तरस्या तथाग्ने च वारुणे नैरृतेऽवतु। इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। ॐ देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। देवी स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं। धवलवर्णा विशुद्धचक्रस्थितां पञ्चमदुर्गा त्रिनेत्राम् अभयपद्मयुग्मकरां दक्षिण ऊरुपुत्रधरां भजेम। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणिरत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलीनितम्बनीं। नमामि स्कन्दमाता। स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छसागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकौपकारिणी सुरेन्द्रवैरघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमञ्जुलां प्रजायनीं प्रजावती नमामि मातरं सतीं स्वकर्मकारगे गतिं हरिप्रयाच्च पार्वतीम् अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिभुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ऐं बीजान्लिका देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता। श्रीं ह्रीं हुं ऐं देवी परवस्या पातु सर्वदा सर्वाङ्गं मे सदा पातु स्कन्दमाता पुत्रप्रदा। वाणवाणामृते हुं फड्बीजसमन्विता उत्तरस्या तथाग्ने च वारुणे नैरृतेऽवतु। इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। ॐ देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। देवी स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं। धवलवर्णा विशुद्धचक्रस्थितां पञ्चमदुर्गा त्रिनेत्राम् अभयपद्मयुग्मकरां दक्षिण ऊरुपुत्रधरां भजें। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणिरत्नकुण्डलधारिणीं प्रफुल्लवन्दनापल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलीनितम्बनीं नमामि स्कन्दमाता स्कन्दधारिणीं। समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छसागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविजां विकारदोषवर्जितां। मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकौपकारिणी सुरेन्द्रवैरघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमञ्जुलां प्रजायनीं प्रजावती नमामि मातरं सतीं। स्वकर्मकारगे गतिं हरिप्रयाच्च पार्वतीम् अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिभुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ऐं बीजान्लिका देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता। श्रीं ह्रीं हुं ऐं देवी परवस्या पातु सर्वदा सर्वाङ्गं मे सदा पातु स्कन्दमाता पुत्रप्रदा। वाणवाणामृते हुं फड्बीजसमन्विता उत्तरस्या तथाग्ने च वारुणे नैरृतेऽवतु। इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। ॐ देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। देवी स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं। धवलवर्णा विशुद्धचक्रस्थितां पञ्चमदुर्गा त्रिनेत्रां अभयपद्मयुग्मकरां दक्षिण ऊरुपुत्रधरां भजें। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणिरत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलीनितम्बनीं। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छसागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकौपकारिणी सुरेन्द्रवैरघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामनीं शिवस्वभावकामिनीं। सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमञ्जुलां प्रजायनीं प्रजावती नमामि मातरं सतीं। स्वकर्मकारगे गतिं हरिप्रयाच्च पार्वतीम् अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिभुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ऐं बीजान्लिका देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता। श्रीं ह्रीं हुं ऐं देवी परवस्या पातु सर्वदा सर्वाङ्गं मे सदा पातु स्कन्दमाता पुत्रप्रदा। वाणवाणामृते हुं फड्बीजसमन्विता उत्तरस्या तथाग्ने च वारुणे नैरृतेऽवतु। इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। ॐ देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। देवी स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं। धवलवर्णा विशुद्धचक्रस्थितां पञ्चमदुर्गा त्रिनेत्राम् अभयपद्मयुग्मकरां दक्षिण ऊरुपुत्रधरां भजें। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणिरत्नकुण्डलधारिणीं प्रफुल्लवन्दनापल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलीनितम्बनीं। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छसागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकौपकारिणी सुरेन्द्रवैरघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमञ्जुलां प्रजायनीं प्रजावती नमामि मातरं सतीं। स्वकर्मकारगे गतिं हरिप्रयाच्च पार्वतीम् अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिभुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ऐं बीजान्लिका देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता। श्रीं ह्रीं हुं ऐं देवी परवस्या पातु सर्वदा सर्वाङ्गं मे सदा पातु स्कन्दमाता पुत्रप्रदा। वाणवाणामृते हुं फड्बीजसमन्विता उत्तरस्या तथाग्ने च वारुणे नैरृतेऽवतु। इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। ॐ देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। देवी स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं। धवलवर्णा विशुद्धचक्रस्थितां पञ्चमदुर्गा त्रिनेत्राम् अभयपद्मयुग्मकरां दक्षिण ऊरुपुत्रधरां भजें। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणिरत्नकुण्डलधारिणीं प्रफुल्लवन्दनापल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलीनितम्बनीं। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छसागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकौपकारिणी सुरेन्द्रवैरघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमञ्जुलां प्रजायनीं प्रजावती नमामि मातरं सतीं। स्वकर्मकारगे गतिं हरिप्रयाच्च पार्वतीम् अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिभुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ऐं बीजान्लिका देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता। श्रीं ह्रीं हुं ऐं देवी परवस्या पातु सर्वदा सर्वाङ्गं मे सदा पातु स्कन्दमाता पुत्रप्रदा। वाणवाणामृते हुं फड्बीजसमन्विता उत्तरस्या तथाग्ने च। वारुणे नैरृतेऽवतु। इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी। सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। ॐ देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य। प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। देवी स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं। धवलवर्णा विशुद्धचक्रस्थितां पञ्चमदुर्गा त्रिनेत्राम् अभयपद्मयुग्मकरां दक्षिण ऊरुपुत्रधरां भजें। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणिरत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलीनितम्बनीं। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छसागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकौपकारिणी सुरेन्द्रवैरघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमञ्जुलां प्रजायनीं प्रजावती नमामि मातरं सतीं। स्वकर्मकारगे गतिं हरिप्रयाच्च पार्वतीम् अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिभुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ऐं बीजान्लिका देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता। श्रीं ह्रीं हुं ऐं देवी परवस्या पातु सर्वदा सर्वाङ्गं मे सदा पातु स्कन्दमाता पुत्रप्रदा। वाणवाणामृते हुं फड्बीजसमन्विता उत्तरस्या तथाग्ने च वारुणे नैरृतेऽवतु। इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी। सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। ॐ देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य। प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। देवी स्कन्दमातायै नमः। सिंहासनगता नित्यं। पद्माञ्चितकरद्वया। शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मां स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं। धवलवर्णा विशुद्धचक्रस्थितां पञ्चमदुर्गा त्रिनेत्राम् अभयपद्मयुग्मकरां दक्षिण ऊरुपुत्रधरां भजें। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणिरत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलीनितम्बनीं। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छसागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकौपकारिणी सुरेन्द्रवैरघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमञ्जुलां प्रजायनीं प्रजावती नमामि मातरं सतीं। स्वकर्मकारगे गतिं हरिप्रयाच्च पार्वतीम् अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिभुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ऐं बीजान्लिका देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता। श्रीं ह्रीं हुं ऐं देवी परवस्या पातु सर्वदा सर्वाङ्गं मे सदा पातु स्कन्दमाता पुत्रप्रदा। वाणवाणामृते हुं फड्बीजसमन्विता उत्तरस्या तथाग्ने च वारुणे नैरृतेऽवतु। इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। ॐ देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। देवी स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मां स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं। धवलवर्णा विशुद्धचक्रस्थितां पञ्चमदुर्गा त्रिनेत्राम् अभयपद्मयुग्मकरां दक्षिण ऊरुपुत्रधरां भजें पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणिरत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलीनितम्बनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छसागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुतां अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकौपकारिणी सुरेन्द्रवैरघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमञ्जुलां प्रजायनीं प्रजावती नमामि मातरं सतीं स्वकर्मकारगे गतिं हरिप्रयाच्च पार्वतीम् अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिभुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ऐं बीजान्लिका देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता। श्रीं ह्रीं हुं ऐं देवी परवस्या पातु सर्वदा सर्वाङ्गं मे सदा पातु स्कन्दमाता पुत्रप्रदा। वाणवाणामृते हुं फड्बीजसमन्विता उत्तरस्या तथाग्ने च वारुणे नैरृतेऽवतु। इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। ॐ देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। इस प्रकार से आज माँ स्कंद माता की पूजा करें और हमारे चैनल में नए हैं तो चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। जय माँ दुर्गे।